वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य अधुना अहम् SSB PGT संस्कृतपाठ्यक्रमाधारेण द्वितीयम् आदर्शप्रश्नपत्रं प्रस्तौमि। गतदिने वयं 30 प्रश्नान् आलोचितवन्तः। अद्य नूतनान् 30 प्रश्नान् आलोचयामः। भवतां कृते अयं प्रयासः उपकाराय कल्पते, अतः भवन्तः ससावधानम् अवलोकयन्तु। सर्वेपि प्रश्नाः परीक्षायै उपयोगिनः वर्तन्ते। तर्हि चलतु आरभामहे। तत्र प्रथमः प्रश्नः अस्ति, प्रेजते इत्यत्र सन्धिः कः? तर्हि धन एजते, अत्र वस्तुतः एङ्गी पररूपम् इति सूत्रमस्ति। तेन सूत्रेण अत्र पररूपसन्धिः भवति। प्रधन एजते प्रेजते इति भवति, न तु प्रैजते। तर्हि अत्र पररूपसन्धिः इति साधु भवति। तदनु प्रश्नः अस्ति, शान्तरसस्य स्थायीभावः कः? शान्तरसस्य स्थायीभावः, एकः प्रश्नः आगमिष्यति परीक्षायां, कस्य रसस्य स्थायीभावः कः? तर्हि शान्तरसस्य स्थायीभावः वर्तते शमः। शमः इति शान्तरसस्य स्थायीभावः। शोकः इति करुणरसस्य, हासः इति हास्यरसस्य, रतिः इति शृङ्गाररसस्य स्थायीभावः वर्तते। तर्हि अत्र समः इति सम्यक् उत्तरं भविष्यति। शान्तरसस्य स्थायीभावः शमः वर्तते। तदनन्तरं अत्र एकम् अवधानं देयं, शमः इत्यस्य कुत्रचित् निर्वेदः अपि आगच्छति। निर्वेदः नाम शमः एव। तर्हि कुत्रचित् विकल्पेषु निर्वेदः आगच्छति चेत् तद् अपि शान्तरसस्य स्थायीभावः भवति। प्रश्नोपनिषदा सम्बद्धः वेदः कः? प्रश्नोपनिषदा सम्बद्धः वेदः कः वर्तते? तर्हि प्रश्नोपनिषद केन वेदेन सम्बद्धः इति प्रश्नस्य आशयः। तर्हि प्रश्नोपनिषदा सम्बद्धः वेदविशेषः अस्ति अथर्ववेदः। मुण्डकोपनिषत्, माण्डुक्योपनिषत्, प्रश्नोपनिषत् इति तत्र अथर्ववेदस्य एव उपनिषदः वर्तन्ते। तर्हि एतस्य सम्यक् उत्तरं भवति अथर्ववेदः। तदनु प्रश्नः अस्ति, अर्थशास्त्रे अन्वीक्षिकी त्रैवार्तानां योगक्षेमसाधनः भवति। बहु समीचीनः प्रश्नः, परीक्षायै उपयोगी वर्तते। अर्थशास्त्रे, कौटिल्य अर्थशास्त्रे अन्वीक्षिकी त्रैवार्तानां, तत्र विद्याविषयकविचारः अस्ति एव। तत्र अन्वीक्षिकी त्रैवार्ता दण्डनीतिः इति तत्र चतस्रः विद्याः आलोचिताः। तर्हि अन्वीक्षिकी त्रैवार्ता दण्डनीतीनां तत्र अन्वीक्षिकी त्रैवार्तानां योगक्षेमसाधनः कः इति प्रश्नः अस्ति। तर्हि तत्र एतस्य उत्तरं भवति दण्ड। तदनु प्रश्नः अस्ति, जतुकर्णीपुत्रः भवति। जतुकर्णीपुत्रः कः? तर्हि एतस्य वस्तुतः जतुकर्णीपुत्रः इति अस्माभिः ज्ञातव्यम्। अत्र विकल्पाः सन्ति, कालिदासः, भवभूतिः, श्रीहर्षः, माघः। तर्हि एतस्य सम्यक् उत्तरं भवति भवभूतिः। भवभूतिः जतुकर्णीपुत्रः इति वर्तते। याज्ञवल्क्यस्मृतौ कति अध्यायाः वर्तन्ते? तर्हि याज्ञवल्क्यस्मृतौ तत्र 3 अध्यायाः सन्ति। तत्र के अध्यायाः तत्र सन्ति? तत्र प्रथमः तत्र तावत् एवम् अध्यायाः सन्ति, आचार, व्यवहार, पुनः प्रायश्चित। तर्हि आचाराध्याय, व्यवहाराध्याय, प्रायश्चित अध्यायः इति तत्र 3 अध्यायाः सन्ति। बहिर्मुखी श्लिष्टवर्गस्य प्रतिनिधिभाषा का? तर्हि भाषा विज्ञानस्य प्रश्नः अयं। तर्हि तत्र का भाषा कस्य वर्गस्य प्रतिनिधिभाषा? बहिर्मुखी श्लिष्टवर्गस्य प्रतिनिधिभाषा वर्तते चीनी, संस्कृतम्, अरबी, तुर्की।
तर्हि एतत् अवश्यं परीक्षायाम् आगन्तुम् अर्हति, यतोहि एतस्य उत्तरं भवति संस्कृतं। बहिमुखी श्लिष्टवर्गस्य प्रतिनिधिभाषा वर्तते संस्कृतम्। उद्गातृसम्बद्धः वेदः कः? उद्गाता इति ऋत्विक् वर्तते। एवं कस्य वेदस्य ऋत्विक् उद्गाता एवं भवितुमर्हति। कस्य वेदस्य ऋत्विक् कः इति अस्माभिः ज्ञातव्यः विषयः। तर्हि उद्गातृसम्बद्धः वेदः भवति सामवेदः। सामवेदस्य ऋत्विक् भवति उद्गाता। निश्चयात्मिका अंतःकरणवृत्तिः वर्तते। निश्चयात्मिक अंतःकरणवृत्तिः साक्षात् नाम परिभाषातः प्रश्नः आगच्छति, दर्शनस्य विषयः। तर्हि बुद्धिः, मनः, अहङ्कारः, चित्तं। तर्हि एतस्य सम्यक् उत्तरं भविष्यति बुद्धिः। निश्चयात्मिक अंतःकरणवृत्तिः भवति बुद्धिः। तदनु प्रश्नः अस्ति, ह्रस्वस्य गुरुसंज्ञां विदधाति। व्याकरणस्य प्रश्नः। ह्रस्ववर्णस्य गुरुसंज्ञाविधानं करोति किं सूत्रं? तर्हि कदाचित् पीजीटी परीक्षायां सूत्रं न पृच्छेत्, तथापि सरलः प्रश्नः अस्ति, अतः आगन्तुम् अर्हति। परन्तु भवन्तः अत्र संशये स्युः, यतोहि ह्रस्ववर्णस्य एव पृच्छति गुरुसंज्ञाविधानं। तर्हि अत्र गुरुसंज्ञाविधायकं सूत्रं द्वयम् अस्ति, दीर्घं च पुनः संयोगे गुरु। परन्तु दीर्घं च इति सूत्रेण दीर्घवर्णस्य गुरुसंज्ञा भवति, परन्तु संयोगे गुरु इति सूत्रेण ह्रस्वस्य गुरुसंज्ञा भवति। तर्हि तस्य उत्तरं भवति संयोगे गुरु। अपुत्रः इत्यत्र समासः कः? तर्हि कदाचित् भवतां मनसि एवं प्रश्नः भवितुमर्हति, न पुत्रः अपुत्रः, परन्तु नये तत्पुरुषः अत्र नास्ति एव। विकल्पेषु नये तत्पुरुषः नास्ति। तर्हि अपुत्रः इत्यत्र कः समासः भविष्यति? तर्हि अपुत्रः इत्यत्र समासः भवति बहुब्रीहि। अविद्यमानः पुत्रः यस्य सः अपुत्रः। तर्हि अविद्यमानः पुत्रः अपुत्रः इति बहुब्रीहि समासः भवति। नाटके कति सन्धयः स्युः? नाटकस्य नाट्यतत्त्वम् इति भवताम् अस्ति सिलेबस् मध्ये। नाटके कति सन्धयः स्युः? नाटकलक्षणे एव तत्र उक्तमस्ति। पञ्चसन्धिसमन्वितं नाटकं भवति। तर्हि नाटके कति सन्धयः भवन्ति? पञ्चसन्धयः भवन्ति। तर्हि ते सन्धयः के? मुखं, प्रतिमुखं, गर्भः, विमर्शः, निर्वहणम् अथवा उपसंहृति इति तत्र पञ्चसन्धयः भवन्ति। तर्हि एतस्य सम्यक् उत्तरं भवति पञ्च। न वित्तेन तर्पणीयो मनुष्यः इति पङ्क्तिः कुत्र वर्तते? पश्यतु, उपनिषद् इत्यस्य एतादृशः प्रश्नः भवितुमर्हति। तत्र कस्याम् उपनिषदि का पङ्क्तिः वर्तते? प्रसिद्धा पङ्क्तिः का इति अस्माभिः अवश्यं स्मरणीया। तर्हि न वित्तेन तर्पणीयो मनुष्यः इति नचिकेतसः वाक्यमस्ति। तर्हि नचिकेतो उपाख्यानं कुत्र अस्ति? कठोपनिषदि। तर्हि एतस्य सम्यक् उत्तरं भवति कठोपनिषदि। उत्तमः छात्रः पठति इत्यत्र उत्तमः इति पदे प्रथमा वर्तते। पश्यतु, वाक्ये पदत्रयमस्ति। पठति क्रियापदं, कः पठति? छात्रः पठति। परन्तु कीदृशः छात्रः? उत्तमः छात्रः। तर्हि उत्तमः इति पदम् अलिङ्गम् अथवा नियतलिङ्गम् अथवा अनियतलिङ्गम् अस्माभिः चेतव्यं। तर्हि उत्तमः इति उत्तमा, उत्तमम् एवम् अपि भवितुमर्हति। उत्तमः छात्रः, उत्तमा बालिका, उत्तमं मित्रं। तर्हि त्रिषु अपि लिङ्गेषु एतत् पदं व्यवह्रियते। विशेषणं पदम् अस्ति एतत्। तर्हि यदि त्रिषु लिङ्गेषु एकस्य एव पदस्य ग्रहणं क्रियते अथवा व्यवहारः दृश्यते तर्हि अनियतलिङ्गं भवति। तर्हि अनियतलिङ्गानां प्रथमा कस्मिन् मात्रे भवति? लिङ्गमात्रे प्रथमा भवति। तर्हि एतस्य सम्यक् उत्तरं भवति लिङ्गमात्रे। कदाचित् प्रातिपदिकार्थमात्रे इति भवन्तः चिन्यु नाम यदि चिन्वन्ति तर्हि तत्र अशुद्धं भवति। तर्हि लिङ्गमात्रे प्रथमा इति भवति। विशेषणानि यदि आगच्छन्ति तत्र लिङ्गमात्रे प्रथमा। गतवर्षे तत्र गतपर्याये SSV लेक्चर्शिप् मध्ये अपि प्रश्नः आसीत्। कृष्णा गौः इत्यत्र प्रथमा कस्मिन् मात्रे भवति? कृष्णा इति विशेषणम् अस्ति गौः इत्यस्य। तर्हि तत्र लिङ्गमात्रे प्रथमा भवति, न तु प्रातिपदिकार्थमात्रे। सहृदयानन्दमहाकाव्यस्य रचयिता वर्तते। प्रमुखः प्रश्नः अस्ति अयम्। अत्र संशयः भविष्यति, यतोहि वयं सौन्दरानन्द इति एकं महाकाव्यं पठामः।
तर्हि सौन्दरानन्दमहाकाव्यस्य रचयिता कः अश्वघोषः, परन्तु अत्र सौन्दरानन्द नास्ति, सहृदयानन्द इति अस्ति। तर्हि अत्र सम्यक् उत्तरं भविष्यति कृष्णानन्दः। कण्ट्रिब्यूशन् ऑफ ओडिशा टू संस्कृत लिटरेचर इत्यस्य प्रश्नः अस्ति। तर्हि कृष्णानन्दस्य कृतिः वर्तते सहृदयानन्दमहाकाव्यम्। मम्मटेन काव्यं कतिविधं, मम्मटमतेन काव्यं कतिविधं वर्तते। काव्यस्य भेदाः अस्माभिः ज्ञातव्याः। तत्र एवं प्रश्नः अपि भवितुमर्हति उदाहरणं दत्वा, यथा निशेषचितचन्दनं स्तनतटं निर्मृष्टरागोधरो। अत्र कस्य काव्यस्य उदाहरणं वर्तते? उत्तमकाव्यस्य उदाहरणं वर्तते। व्यङ्ग्यप्रधानं काव्यं भवति, उत्तमं काव्यं भवति। तर्हि मम्मटस्य मतानुसारं काव्यं कतिविधं भवति? तत्र मम्मटः काव्यं त्रिधा विभनक्ति, अथवा मम्मटमतेन काव्यं त्रिधा विभज्यते। तर्हि किं किं तत् काव्यम्? उत्तमं काव्यं, मध्यमं काव्यम्, अधमं काव्यं। तर्हि यत्र व्यङ्ग्यस्य प्रधानता एव नास्ति, अथवा व्यङ्ग्यविहीनं काव्यं यद् भवति, व्यञ्जनावृत्त्या नामत्र विहीनं भवति, तर्हि तत्र अधमकाव्यं भवति। अधमकाव्यमपि द्विधा विभज्यते, शब्दचित्रम् अर्थचित्रम् इति। तर्हि एतस्य सम्यक् उत्तरं भवति त्रिविधं। तदनु प्रश्नः अस्ति, आतपत्र इति उपाधिना विभूषितः कः? तर्हि आतपत्र इति उपाधिः कस्य महाकवेः वर्तते? तर्हि आतपत्रः भवति भारवी। घण्टामाघ भवति, तत्र घण्टामाघ इति माघस्य विशेषणं भवति। कालिदासस्य दीपशिखा इति भवति, परन्तु आतपत्र कस्य वर्तते? भारवेः विशेषणमस्ति। तर्हि भारविः आतपत्र इति उपाधिना विभूषितः। बृहत्कथा कस्य कृतिः? स्टोरी एंड फेबल्स इति अस्ति, कथासाहित्यं। तर्हि बृहत्कथा इति प्रसिद्धः ग्रन्थः अस्ति, उपजीव्यग्रन्थः वर्तते। एतां बृहत्कथाम् आधारीकृत्य परवर्तिनी काले बहुभिः विद्वद्भिः, बहुभिः कविभिः नैके कथाग्रन्थाः विरचिताः। तर्हि बृहत्कथायाः कर्ता कः? बृहत्कथायाः कर्ता वर्तते गुणाढ्यः। तर्हि कृतिः कस्य? गुणाढ्यस्य। प्रेतकल्पवर्णना कस्मिन् पुराणे वर्तते? पुराणस्य प्रश्नः, कस्मिन् पुराणे कः विषयः वर्णितः? पुराणस्य नाम श्लोकसङ्ख्या का? पुराणस्य विभाजनं केन कृतम्? एवं तत्र भगवतः केन अङ्गेन सह किं पुराणं सम्बद्धम् इति अस्माभिः स्मरणीयम् अस्ति। बृहत्पुराणं किं, लघुपुराणं किं? वयम् अग्रे अग्रे नूतनानां प्रश्नानाम् आलोचनाप्रसङ्गे तान् सर्वान् अपि विषयान् आलोचयामः। तर्हि प्रेतकल्पवर्णना कुत्र वर्तते? कस्मिन् पुराणे? तर्हि प्रेतकल्पवर्णना अत्र गरुडपुराणे वर्तते। गरुडपुराणस्य विषयः अयम्। उपमितीकरणं किम्? उपमितीकरणम् इत्यस्य को अर्थः? उपमितीकरणं नाम सादृश्यज्ञानं, पदज्ञानम्, इन्द्रियं, व्याप्तिज्ञानं। तर्हि उपमितीकरणं भवति सादृश्यज्ञानम्। ऋग्वेदे कति बालखिल्यसूक्तानि सन्ति? बालखिल्यसूक्तसङ्ख्या का इति पृच्छति। तर्हि ऋग्वेदस्य सूक्तसङ्ख्या यदि पृच्छति तर्हि 28 परन्तु बालखिल्यसूक्तानि कति सन्ति? तर्हि तत्र बालखिल्यसूक्तानि भवन्ति 11। बालखिल्यसूक्तानि विहाय कति सूक्तानि भवन्ति? 17,100। तर्हि 11 सूक्तानि तत्र बालखिल्यसूक्तानि भवन्ति। अन्यताक्षरावसानो भवति। पश्यतु, लक्षणम् एव अन्यताक्षरावसानो भवति। तत्र ऋग् यजुः साम अथर्व। तर्हि एतस्य उत्तरं भवति यजुः। अन्यताक्षरावसानो यजुः। परिणामवादः वर्तते। परिणामवादः अथवा भुक्तिवादः इति उच्यते। किं दर्शनं? न्यायदर्शनं, साङ्ख्यदर्शनं, वेदान्तदर्शनं, जैनदर्शनं। तर्हि एतस्य सम्यक् उत्तरं भवति साङ्ख्यदर्शनं। साङ्ख्यदर्शनं परिणामवादः इति कथ्यते। यास्कमते कति पदानि भवन्ति? तत्र कति पदानि, पदजातानि अपि उच्यन्ते। तर्हि यास्कस्य मतानुसारं तत्र 4 पदानि भवन्ति। नामाख्यात उपसर्गनिपाताश्च इति। तत्र 6 भावविकाराविषये अपि तत्र उक्तं वर्तते। 5 तत्र निरुक्तं निर्वाचनसिद्धान्तः अपि तत्र उक्तं वर्तते। वर्णागमो, वर्णविपर्ययः इत्यादयः 5 विषयाः।
तर्हि अत्र केवलं पदानि कति इति पृच्छति तर्हि 4 पदानि भवन्ति। विष्णुदेवतासम्बद्धः रसः कः? पश्यतु, प्रमुखः प्रश्नः, प्रतिनिधिप्रश्नः अस्ति, कस्य रसस्य देवता कः इति अस्ति। तर्हि यदि वयं पश्यामः तत्र शृङ्गाररसः वीर अद्भुत शान्त इति अस्ति, तर्हि शान्तरसस्य नारायणः लक्ष्मीनारायणेपि कुत्रचित् उक्तं वर्तते, नारायणः भवति। पुनः तत्र अद्भुतरसः गन्धर्वदेवता भवति, तत्र वीररसः यत्र भवति तत्र महेन्द्र अथवा इन्द्रदेवता भवति। तर्हि शृङ्गाररसस्य भवति विष्णुः, तर्हि विष्णुः शृङ्गारस्य देवता वर्तते। तर्हि एतस्य सम्यक् उत्तरं भवति शृङ्गारः। कविषु कालिदासः श्रेष्ठः अत्र निर्धारणं कृतम्। अत्र सप्तमी अस्ति खलु, तर्हि यतश्च निर्धारणम् इति सूत्रेण अत्र निर्धारणे षष्ठी सप्तमी विभक्ति भवतः। तर्हि अत्र निर्धारणं केन क्रियते? तत्र निर्धारणं जात्या गुणेन संज्ञया क्रियया अपि भवति। तर्हि अत्र मित्राणां तत्र छात्राणां छात्रेषु वा मैत्रः पटुः इति अस्ति उदाहरणं कौमुद्याः। तथैव कविषु कालिदासः श्रेष्ठः इति उच्यते चेत् तर्हि अत्र सम्यक् उत्तरं भविष्यति संज्ञया। कालिदासः इति संज्ञावाचकं पदमस्ति, तर्हि संज्ञाद्वारा एव निर्धारणं क्रियते। 20 सर्गात्मकम् अस्ति महाकाव्यं, 20 सर्गात्मकम् अर्थात् कस्य महाकाव्यस्य सर्गसङ्ख्या 20 वर्तते। तर्हि एतस्य सम्यक् उत्तरं भवति शिशुपालवद्धं। शिशुपालवद्धं 20 सर्गात्मकम् अस्ति। मेघदूते नायिका का? मेघदूतस्य नायिका वर्तते, तत्र नायिकायाः नामग्रहणं न क्रियते, नायकस्यापि नाम न स्वीकृतं, तथापि तत्र नायिका का इति पद्मावती, विशालाक्षी, यक्षधारा, गन्धवती। कदाचित् यक्षधारा इति भवितुमर्हति, परन्तु नाम इति अत्र पृच्छति। यक्षिणी इति वयं जानीमः, परन्तु अत्र नाम अस्ति विशालाक्षी, नायिकायाः नाम वर्तते विशालाक्षी। निर्मक्षिकम् इत्यत्र कः समासः? निर् इति अव्ययं वर्तते आदौ, मक्षिकाणाम् अभावः, अभाव अर्थे निर् इति अव्ययं समस्यते। तर्हि निर्मक्षिकम् इत्यत्र समासः अस्ति अव्ययीभावः। नासतो विद्यते भावः नाभावो विद्यते सतः इति पङ्क्तिः साक्षात् एतत् दर्शनं कुत्र अस्ति? पश्यतु, अत्र सत्कार्यवादः वर्तते, तत्र सांख्यदर्शनस्य विषयः अयं, परन्तु इयं पङ्क्तिः कुत्र अस्ति? रामायणे, भागवते, ब्रह्मसूत्रे, भगवद्गीतायां। तर्हि अत्र एवमपि भवितुमर्हति, दर्शनमिति स्थाने यदि पङ्क्तिः पृच्छति अथवा श्लोकांशः कुत्र, तर्हि भगवद्गीतायाः अपि अस्ति, साक्षात् उक्तिः अस्ति, अतः अस्माभिः भगवद्गीतायाम् इति चेतव्यम्। अत्र एतेषु ब्रह्मसूत्रेपि आत्मतत्त्वविवेचनं कृतम्, अत्रापि अयं सिद्धान्तः वर्तते, परन्तु इयं पङ्क्तिः साक्षात् अत्र लिखिता वर्तते, तर्हि एतस्य सम्यक् उत्तरं भविष्यति भगवद्गीतायाम्। एवं प्रकारेण इमे प्रतिनिधिप्रश्नाः भवतां कृते उपयोगिनः वर्तन्ते, परीक्षायै अत्यन्तम् उपयोगिनः भवन्ति। भवन्तः अवश्यं एतान् प्रश्नान् स्मरन्तु, एतेषां प्रश्नानाम् आधारेण भवन्तः नूतनानां प्रश्नानां निर्माणं कृत्वा सिद्धतां कुर्वन्तु। समयः स्वल्पः, अहं यथाशक्ति भवतां सहयोगं करोमि। अहं चिन्तयामि मम प्रयासः भवतां कृते अवश्यं लाभाय कल्पेत। यदि भवन्तः इच्छन्ति एतत् अन्येषां परीक्षार्थिनां कृते प्रेरयन्तु, प्रेषयन्तु, भवतां प्रतिपुष्टिं प्रयच्छन्तु। अहं भवतां प्रतिपुष्टिं कामये। अस्तु, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।